ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अथातो मात्राशीतियम् अध्यायं व्याख्यास्यामः। इति ह स्माह भगवान् आत्रेयः। मात्राशीर्षात् आहारमात्रा पुनरग्निबलापेक्षिणी। यावद्धि अस्य अशनम् अशितम् अनुपहत्य प्रकृतिं यथाकालं जरां गच्छति तावत् अस्य मात्रा प्रमाणं वेदितव्यं भवति। तत्र शालिषष्टिक मुद्गलावकपिञ्जल एण शश शरभ शम्बरादीनि आहारद्रव्याणि प्रकृतिलघून्यपि मात्रापेक्षीणी भवन्ति। तथा पिष्टेक्षु क्षीर विक्रेति तिल माशानुपौदकपिशितादीनि आहारद्रव्याणि प्रकृतिगुरूण्यपि मात्राम् एवापेक्षन्ते। न चैवम् उक्ते द्रव्ये गुरुलाघवम् अकारणं मन्येत। लघूनि हि द्रव्याणि वाय्वग्निगुणबहुलानि भवन्ति। पृथ्वी सोम गुणबहुलानीतराणि। तस्मात् स्वगुणात् अपि लघून्यग्निसन्दुक्षण स्वभावानि अल्पदोषाणि चोच्यन्तेऽपि सौहित्योपयुक्तानि गुरूणि पुनर्नाग्निसन्दुक्षण स्वभावानि असामान्यात्। अतः च अतिमात्रं दोषवन्ति सौहित्योपयुक्तानि अन्यत्र व्यायामाग्निबलात्। शैषा भवति अग्निबलापेक्षिणी मात्रा। न च नापेक्षते द्रव्यं द्रव्यापेक्षया च त्रिभागसौहित्यम् अर्धसौहित्यं वा गुरूणाम् उपदिश्यते। लघूनाम् अपि च नातिसौहित्यम् अग्नेर्युक्त्यर्थम्। मात्रावद्धि अशनम् अशितम् अनुपहत्य प्रकृतिं बलवर्णसुखायुषा योजयति उपयोक्तारम् अवश्यम् इति। भवन्ति चात्र गुरुपिष्टमयं तस्मात् तण्डुलान् पृथुकान् अपि न जातु भुक्तवान् खादेन् मात्रां खादेत् बुभुक्षितः। वल्लूरं शुष्कशाकानि शालुकानि विषानि च नाभ्यसेत् गौरवान् मांसं कृशं नैवोपयोजयेत्। कूर्चिकांश्च किलाटांश्च शौकरं गव्यमाहिषे मत्स्यान् च माशांश्च यवकांश्च न शीलयेत्। षष्टिकाञ्छालिमुद्गांश्च सैन्धवामलकेयवान् आन्तरिक्षं पयः सर्पीः झाङ्गलं मधु चाभ्यसेत्। तच्च नित्यं प्रयुञ्जीत स्वास्थ्यम् एनानुवर्तते अजातानां विकाराणाम् अनुत्पत्तिकरं च यत्। अत ऊर्ध्वं शरीरस्य कार्यम् अक्षञ्जनादिकं स्वस्थवृत्तिम् अभिप्रेत्य गुणतः सम्प्रवक्ष्यते। सौवीरम् अञ्जनं नित्यं हितम् अक्ष्णो प्रयोजयेत्। पञ्चरात्रेष्टरात्रे वा श्रावणार्थे रसाञ्जनम्। चक्षुस्तेजोमयं तस्य विशेषाच्छ्लेष्मतोभयं। ततः श्लेष्महरं कर्म हितं दृष्टे प्रसादनं। दिवा तन्न प्रयोक्तव्यं नेत्रयोस्तीक्ष्णमञ्जनं। विरेकदुर्बला दृष्टि
रादित्यं प्राप्य सीदति तस्मात् श्राव्यं निशायां तु ध्रुवम् अञ्जनमिष्यते यथा हि कनकादीनां मलीनां विविधात्मनां धूतानां निर्मलां शुद्धिस्तैलचेलकचादिभिः एवं नेत्रेषु मर्त्यानाम् अञ्जनश्चोतनादिभिः दृष्टिर्निराकुला भाति निर्मले नभसिन्धुवत् हरेणुकां प्रियङ्गुं च पृथ्वीकां केशरं नखम् ह्रीवेरं चन्दनं पत्रं त्वग्एलोषीरपद्मकं ध्यामकं मधुकं मांसी गुग्गुल्वगुरुशर्करं न्यग्रोधोदुम्बराश्वत्थ प्लक्षलोद्रत्वचः शुभाः वन्यं सर्जरसं मुस्तं शैलेयं कमलोत्पले श्रीवेष्टकं शल्लकीं च शुकबर्हम् अथापि च पिष्ट्वालिं पेच्छरेशिकां ताम्वर्तिं यवसन्निभाम् अङ्गुष्ठसंमितां कुर्यात् अष्टाङ्गुलसमां भिषक् शुष्कां निगर्भां ताम्वर्तिं धूमनेत्रार्पितां नरः स्नेहाक्ताम् अग्निसंप्लुष्टां पिबेत् प्रायोगिकीं सुखां वसाग्रेतमधुच्छिष्टैर्युक्तियुक्तैर्वरौषधैः वर्तिं मधुरकैः कृत्वा स्नैहिकीं धूममाचरेत् श्वेता ज्योतिस्मती चैव हरितालं मनःशिला गन्धाश्चागुरुपत्राद्या धूमं मूर्धविरेचने गौरवं शिरसः शूलं पीनसार्धावभेदको कर्णाक्षिशूलं कासश्च हिक्काश्वासौ गलग्रहः दन्तदौर्बल्यम् आश्रावः श्रोत्रघ्राणाक्षिदोषजः पूतिर्घ्राणस्य गन्धश्च दन्तशूलम् अरोचकः हनुमन्याग्रहः कण्डुः कृमयः पाण्डुतामुखे श्लेष्मप्रसेको वैश्वर्यं गलशुण्ड्यूपजिह्विका खालित्यं पिञ्जरत्वं च केशानां पतनं तथा क्षवथुश्चातितन्द्रा च बुद्धेर्मोहोऽतिनिद्रता धूमपानात् प्रशाम्यन्ति बलं भवति चाधिकं शिरोरुहकपालानाम् इन्द्रियाणां स्वरस्य च न च वातकफात्मानो बलिनोऽप्यूर्ध्वजत्रुजाः धूमवक्त्रकपानस्य व्याधयः स्युः शिरोगताः प्रयोगपाने तस्याष्टौ कालासम्परिकीर्तिताः वातश्लेष्मा समुत्क्लेशः कालेष्वेषु हि लक्ष्यते स्नात्वा भुक्त्वा समुल्लिख्य क्षुत्वा दन्तान्निघ्रस्य च नावनञ्जननिद्रान्ते चात्मवान् धूमपो भवेत् तथा वातकफात्मानो न भवन्त्यूर्ध्वजत्रुजाः रोगास्तस्य तु पेयाः स्युरापानास्त्रिस्त्रयस्त्रयः परं द्विकालपायी स्यात् अह्नः कालेषु बुद्धिमान् प्रयोगे स्नैहिके त्वेकं वैरेच्यं त्रिचतुः पिबेत् रत्कण्ठेन्द्रियसंशुद्धिर्लघुत्वं शिरसः समः यथेरितानां दोषाणां सम्यक् पीतस्य लक्षणं बाधिर्यमान्द्यमूकत्वं रक्तपित्तं शिरोभ्रमम् अकाले चातिपीतश्च धूमः कुर्यात् उपद्रवान्
तत्रेष्टं सर्पिषः पानं नावनञ्जनतर्पणम् स्नैहिकं धूमजे दोषे वायुः पित्तानुगो यदि शीतं तु रक्तपित्ते स्यात् श्लेष्मपित्ते विरूक्षणम् परं त्वत्तः प्रवक्ष्यामि धूमो येषां विगर्हितः न विरिक्तः पिबेद्धूमं न कृते बस्ति कर्मणि न रक्ति न विषेणार्तो न शोचन्न च गर्भिणी न श्रमेण मदेनामे न पित्तेन प्रजागरे न मूर्च्छाभ्रमतृष्णासु न क्षीणेनापि चक्षते न मद्यदुग्धे पीत्वा च न स्नेहं न च माक्षिकम् धूमं न भुक्त्वा दध्ना च न रक्षः क्रुद्ध एव च न तालुशोषेतिमिरे शिरस्य विहितेन च न शङ्खकेन रोहिण्यां न मेहेन मदात्यये एषु धूमम् अकालेषु मोहात् पिबति यो नरः रोगास्तस्य प्रवर्धन्ते दारुणा धूमविभ्रमात् धूमयोग्यः पिबेद्दोषे शिरोघ्राणाक्षि संश्रये घ्राणेनस्येन कण्ठस्थे मुखेन घ्राणपो भवेत् घ्राणेनस्येन कण्ठस्थे मुखेन घ्राणपो वमेत् आस्येन धूमकवलान् पिबेन् घ्राणेन नोद्वमेत् प्रतिलोमं गतो यासु धूमो हिंस्याद् हि चक्षुषि रुज्वङ्गचक्षुस्तच्चेता सुपविष्टस्त्रिपर्ययम् पिबेच्छिद्रं पिधायैकं नासया धूमम् आत्मवान् चतुर्विंशतिकं नेत्रं स्वाङ्गुलिभिर्विरेचने 32 अङ्गुलं स्नेहे प्रयोगेऽध्यर्धम् इष्यते ऋजुत्रिकोशाफलितं कोलास्थ्यग्रप्रमाणितम् बस्तिनेत्रसमद्रव्यं धूमनेत्रं प्रशस्यते दूराद्विनिर्गतः पर्वत् छिन्नो नाडीतनुकृतः नेन्द्रियं बाधते धूमो मात्राकालनिषेवितः यदा चोरश्च कण्ठश्च शिरश्च लघुतां व्रजेत् कफश्च तनुतां प्राप्तः सुपीतं धूममादिशेत् अविशुद्धः स्वरो यस्य कण्ठश्च स कफो भवेत् स्तिमितो मस्तकश्चैवम् अपीतं धूममादिशेत् तालुमूर्धा च कण्ठश्च शुष्यते परितप्यते त्रस्यते मुह्यते जन्तु रक्तं च स्रवतेऽधिकं शिरश्च भ्रमतेत्यर्थं मूर्च्छा चास्योपजायते इन्द्रियाण्युपतप्यन्ते धूमेत्यर्थं निषेविते वर्षे वर्षेणुतैलं च कालेषु त्रिषु नाचरेत् प्रावृत् शरद्वसन्तेषु गतमेघेन भस्तले नस्य कर्म यथा कालं यो यथोक्तं निषेवते न तस्य चक्षुर्न घ्राणं न श्रोत्रम् उपहन्यते न स्युस्वेता न कपिला केशाश्मश्रूणि वा पुनः न च केशाः प्रमुच्यन्ते वर्धन्ते च विशेषतः मन्यास्तम्भः शिरः शूलम् अर्दितं हनुसङ्ग्रहः पीनसार्धावभेदौ च शिरः कम्पश्च साम्यति
शिरः शिरः कपालानां सन्धयः स्नायुकण्डराः नावन प्रीणिताश्चास्य लभन्तेऽभ्यधिकं बलम् मुखं प्रसन्नोपचितं स्वरः स्निग्धः स्थिरो महान् सर्वेन्द्रियाणां वैमल्यं बलं भवति चाधिकं न चास्य रोगा सहसा प्रभवन्त्यूर्ध्वजत्रुजाः जीर्यतश्चोत्तमाङ्गेषु जरा न लभते बलं चन्दनागुरुणि पत्रं दार्वी त्वं मधुकं बलाम् प्रपौण्डरीकं सूक्ष्मैलां विडङ्गं बिल्वमुत्पलं ह्रीबेरम् अभयं वन्यं त्वं मुस्तं सारिवां स्थिरां जीवन्तीं प्रश्निपर्णिं च सुरदारुसतावरीं हरेणुं बृहतीं व्याघ्रीं सुरभिं पद्मकेशरं विपाचयिच्छतगुणे माहेन्द्रे विमलेम्भसि तैलाद्दशगुणं शेषं कषायम् अवतारयेत् तेन तैलं कषायेण दश कृत्वो विपाचयेत् अथास्य दशमे पाके समांसं छागलं पयः दद्यात् एषोऽणुतैलस्य नावनीयस्य संविधिः अस्य मात्रां प्रयुञ्जीत तैलस्यार्धफलोन्मितां स्निग्धस्विन्नोत्तमाङ्गस्य पिचुना नावनैस्त्रिभिः त्र्यहाच सप्ताहम् एतत् कर्म समाचरेत् निवातोष्णसमाचारी हितासी नियतेन्द्रियः तैलम् एतत् त्रिदोषघ्नम् इन्द्रियाणां बलप्रदम् प्रयुञ्जानो यथा कालं यथोक्तान् अश्नुते गुणान् आपोथिताग्रं द्वौ कालौ कषाय कटुतिक्तकं भक्षयेद्दन्तपवनं दन्तमांसान्यबाधयन् निहन्ति गन्धं वैरस्यं जिह्वादन्तास्य जम्मलं निष्कृष्य रुचिम् आधत्ते सद्योदन्तविशोधनं करञ्जकरवीरार्क मालतीककुभासनाः शस्यन्ते दन्तपवने ये चाप्येवं विधाद्रुमाः सुवर्णारूप्यताम्राणि त्रपुरीतिमयानि च जिह्वानिर्लेखनानि स्युरतीक्ष्णान्यन्द्रुजूनि च जिह्वामूलगतं यच्च मलम् उच्छ्वासरोधि च दुर्गन्ध्यं भजते तेन तस्माज्जिह्वां विनिर्लिखेत् धार्यान्यास्येन वैषद्य रुचिसौगन्ध्यमिच्छता जातिकटुकपूगानां लवङ्गस्य फलानि च कक्कोलस्य फलं पत्रं ताम्बूलस्य शुभं तथा कर्पूरनिर्यासः सूक्ष्मैलाया फलानि च हन्वोर्बलं स्वरबलं वदनोपचयः परः स्यात्परं च रसज्ञानम् अन्ये च रुचिरुत्तमा न चास्य कण्ठशोषः स्यान्नोष्ठयो स्फुटनाद्भयम् न च दन्ताः क्षयं यान्ति दृढमूला भवन्ति च न शूल्यन्ते न चाम्लेन हृष्यन्ते भक्षयन्ति च परान् अपि खरान् भक्ष्यांस्तेलगण्डूषधारणात् नित्यं स्नेहार्द्रशिरसः
शिरः शूलं न जायते न खालित्यं न पालित्यं न केशाः प्रपतन्ति च बलं शिरः कपालानां विशेषेणाभिवर्धते दृढमूलाश्च दीर्घाश्च कृष्णाः केशा भवन्ति च इन्द्रियाणि प्रसीदन्ति सुत्वग्भवति चाननम् निद्रालाभः सुखं च स्यान् मूर्ध्नि तैलनिषेवणात् न कर्णरोगावातोत्था न मन्याहनुसङ्ग्रहः नोच्चैश्रुतिर्न बाधिर्यम् स्यान्नित्यं कर्णतर्पणात् स्नेहाभ्यङ्गाद्यथा कुम्भश्चर्मस्नेहविमर्दनात् भवत्युपाङ्गादक्षश्च दृढः क्लेशसहो यथा तथा शरीरम् अभ्यङ्गात् दृढं सुत्वक् च जायते प्रशान्तमारुताबाधं क्लेशव्यायामसंसहं स्पर्शनेभ्यधिको वायुः स्पर्शनं च त्वगाश्रितं त्वच्च परमभ्यङ्गस्तस्मात् तं शीलयेन्नरः न चाभिघाताभिहतं गात्रम् अभ्यङ्गसेविनः विकारं भजतेत्यर्थं बलकर्मणि वा क्वचित् सुस्पर्शोपचिताङ्गश्च बलवान् प्रियदर्शनः भवत्यभ्यङ्गनित्यत्वान् नरोल्पजर एव च खरत्वं स्तब्धतारोक्षं श्रमः सुप्तिश्च पादयोः सद्य एवोपशाम्यन्ति पादाभ्यङ्गनिषेवणात् जायते सौकुमार्यं च बलं स्थैर्यं च पादयोः दृष्टिप्रसादं लभते मारुतश्चोपशाम्यति न च स्याद्गृद्धसीवातः पादयोः स्फुटनं न च शिरास्नायुसङ्कोचः पादाभ्यङ्गेन पादयोः दौर्गन्ध्यं गौरवं तन्द्रां कण्डुं मलमरोचकं स्वेदबीभत्सतां हन्ति शरीरपरिमार्जनं पवित्रं वृष्यम् आयुष्यं श्रमस्वेदमलापहं शरीरबलसन्धानं स्नानम् ओजस्करं परं काम्यं यशस्यम् आयुष्यम् अलक्ष्मीघ्नं प्रहर्षणं श्रीमत्पारिषदं सस्तं निर्मलाम्बरधारणं वृष्यं सौगन्ध्यम् आयुष्यं काम्यं पुष्टिबलप्रदं सौमनस्यम् अलक्ष्मीघ्नं गन्धमाल्यनिषेवणं धन्यं मङ्गल्यम् आयुष्यं श्रीमद्व्यसनसूदनं हर्षणं काम्यम् ओजस्यं रत्नाभरणधारणं मेध्यं पवित्रम् आयुष्यम् अलक्ष्मीकलिनाशनं पादयोर्मलमार्गाणां शौचाधानम् अभीक्ष्णसः पौष्टिकं वृष्यमायुष्यं शुचिरूपविराजनं केशश्मश्रूनखादीनां कल्पनं सम्प्रसादनं चक्षुष्यं स्पर्शनहितं पादयोर्व्यसनापहं बल्यं पराक्रमसुखं वृष्यं पादत्रधारणम् इते प्रशमनं बल्यं गुप्त्यावरणशङ्करं घर्मानिलरजोऽम्बुघ्नं छत्रधारणमुच्यते स्खलतः सम्प्रतिष्ठानं
शत्रूणां च निषूदनम् अवष्टम्भनमायुष्यं भयघ्नं दण्डधारणं नगरी नगरस्यैव रथस्यैव रथी यथा स्वशरीरस्य मेधावी कृत्येष्वहितो भवेत्। भवति चात्र मृत्युपायान्निषेवेत येषुर्धर्मा विरोधिनः शमम् अध्ययनं चैव सुखम् एवं समश्नुते। तत्र श्लोकाः मात्रा द्रव्याणि मात्रां च संसृत्य गुरुलाघवम् द्रव्याणां गर्हितोऽभ्यासो येषां च सस्यते अञ्जनं धूमवर्तिश्च त्रिविधा वर्ते कल्पना धूमपानगुणः काला पानमानं च यस्य यत् व्यापत्तिचिह्नं भैषज्यं धूमो येषां विगर्हितः पेयो यथा यन्मयं च नेत्रं यस्य च यद्विदम् नस्य कर्मगुणानस्तः कार्यं यच्च यथा यदा भक्षयेद्दन्तपवनं यथा यद्गुणं च यदर्थं यानि चास्येन धार्याणि कवलग्रहे तैलस्य ये गुणादिष्टः शिरस्तैलगुणाश्च ये कर्णतैले तथाभ्यङ्गे पादाभ्यङ्गेऽङ्गमार्जने स्नाने वाससि शुद्धे च सौगन्ध्ये रत्नधारणे शौचे संहरणे लोम्नां पादतच्छत्रधारणे गुणामात्राशीतीयेऽस्मिन् तथोक्ता दण्डधारणे इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने मात्राशीतीयो नाम पञ्चमोऽध्यायः। इति श्री धन्वन्तरि अर्पणम् अस्तु।